सीतापते विधिकरार्चितकूर्मराज भण्डारितो नृहरितीर्थमुनीन्द्रलब्ध आनन्दतीर्थमुनिवंशयतीन्द्रपूज्य श्रीमूलराम भवता तव सुप्रभातम्। सीतापते विधिकरार्चितकूर्मराज भण्डारितो नृहरितीर्थमुनीन्द्रलब्ध आनन्दतीर्थमुनिवंशयतीन्द्रपूज्य श्रीमूलराम भवता तव सुप्रभातम्। श्रीरामदूत हनुमान् यदुनाथदास श्रीभीमसेन वररौप्यपुरावतार श्रीव्यासहृत्प्रियतमामितशुद्धबुद्धे श्रीमध्वराज भवता तव सुप्रभातम्। ब्रह्माज्ञयादिति कुले बहुदोषपूर्णे जातोऽपि भक्तिभरितो भुवनं समस्तम् योऽपि हनोति विशदाम्बरशङ्कुकर्णा श्रीराघवेन्द्र भवता तव सुप्रभातम्। दैत्येश्वरं हरिविरोधि हिरण्यकन्तम् योनिनयो हरिपदं पितरं स्वभक्त्या प्रह्लादमर्त्य हरिसम्भवकारणात्मन् श्रीराघवेन्द्र भवता तव सुप्रभातम्। सोमान्वयोद्भव समस्तसुराजमौळे भूभारसंहरणतोषित कृष्णमूर्ते बाह्लीकराज बहुराज सुधर्मधामन् श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीकृष्णदेव नृपतिः सकलं स्वराज्यम् यस्मै स्वमप्यमलयार्पयदात्मभक्त्या श्रीव्यासराज विदुषां वरदिव्यमूर्ते श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीमूलरामपदपङ्कजलोलभृङ्ग श्रीपूर्णबोधमतरम्यसुधाब्धिचन्द्र श्रीगौतमान्वयविभासक भव्यसूर्य श्रीराघवेन्द्र भवता तव सुप्रभातम्। स्वीयान् समस्तनिगमान् प्रविलोक्य सूक्ष्मे सद्भाट्टसङ्ग्रहविषेयदुवर्यवक्त्रे श्रीजैमिनिर्यमभिपूजयतेति मोदात् श्रीराघवेन्द्र भवता तव सुप्रभातम्। स्पष्टार्थकैरनतिविस्तृतसूक्ष्मवाक्यैः सूत्रार्थभासकमवेक्ष्य च तन्त्रदीपम् व्यासो यशोभिरभिपूरयते सदायम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। स्वस्वीयशास्त्रगतमर्थमतोऽधिकम् च दृष्ट्या यदीयकृतिषु प्रणयाति नम्राः अर्चन्ति पाणिनिमुखाय मगाधबोधाः श्रीराघवेन्द्र भवता तव सुप्रभातम्। रम्या सुधा परिमलोल्लसिता चकासे सच्चन्द्रिकापि शुशुभे विलसत्प्रकाशा टीकाश्चले सुरभितैः स्फुटभावदीपैः श्रीराघवेन्द्र भवता तव सुप्रभातम्। रम्यार्धरत्नपरिभूषित सर्वगात्री सर्वाश्रुती स्वशिरसा सहितेन्दिरायम् आरोप्य रक्षति सदा निगमान्तराज्ये श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीवेङ्कटार्यवरतिं मणगोपिकाम्बा दम्पत्यनुत्तमतपः फलवैणिकाग्र्या दारिद्र्यदुःखभयभञ्जन पुण्यमूर्ते
श्रीराघवेन्द्र भवता तव सुप्रभातम्। आनन्दतीर्थ जयतीर्थ कवीन्द्रतीर्थाः श्रीरामचन्द्र विभुदेन्द्र जयेन्द्र तीर्थाः आशीषतं प्रददतस्पृहयन्ति तस्मै श्रीराघवेन्द्र भवता तव सुप्रभातम्। वादीन्द्रतीर्थसुमतीन्द्रमुखास्तुवन्ति कर्मन्दिनो गुरुगुणस्तवनैरुदारैः त्वां पश्यताननुगृहाण दयार्द्रदृष्ट्या श्रीराघवेन्द्र भवता तव सुप्रभातम्। गार्हस्थ्यमुत्तममयाचितलब्धवृत्त्या कष्टेन योनिरवहोह्वधुनाश्रितान् स्वान् सर्वेष्टलाभपरिपुष्टतनून् करोषि श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीमत्सुधीन्द्रवरयोगि सरस्वतीभ्याम् सम्प्रेरितो यतिवरद्भूर्बहुनाश्रमेण मन्त्रान् जपस्यनुदिनं जगतीं पुनासि श्रीराघवेन्द्र भवता तव सुप्रभातम्। गङ्गादिपुण्यसरितः प्रणयाति बद्धाः सद्रत्नहेमजलकुम्भशतैरिदानीम् त्वां स्नापयन्ति विधिवत्यजयोगनिद्राम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। मन्दारपुष्पदधिकुङ्कुममुख्यवस्तु प्रत्यर्घमङ्गलकरं वनितामुनीनाम् नीराजनं विदधतेऽद्यसुरत्नदीपैः श्रीराघवेन्द्र भवता तव सुप्रभातम्। एते च कश्यपमुखा मुनयः श्रुतिस्रैः आशीर्वचोभिरधुना श्लिषमर्पयन्ति लब्ध्वा श्लिषं वरमधार्धिजनाय दद्याः श्रीराघवेन्द्र भवता तव सुप्रभातम्। एते नृपा धनचयं बहुवाहनस्थम् आनीय दर्शनकृते बहिरावसन्ति तान् पालयाद्य कृपया निरपेक्षयोगीन् श्रीराघवेन्द्र भवता तव सुप्रभातम्। एषा समस्तजनता पररात्रकाले सीतार्थितापि दधती वसनं जलार्द्रम् त्वां सेवतेध परिपूरय तत्तदिष्टम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीमूलराम जय दिग्विजयाख्य रामान् वैकुण्ठवासमधपूजयितुं समेहि सर्वेऽप्यमी विधिकरा विहितात्मकृत्याः श्रीराघवेन्द्र भवता तव सुप्रभातम्। धन्या इमे तव गुणस्तवनैरसङ्ख्यैः कण्ठोद्गतैर्दश दिशामशुभं हरन्ति शृण्वन्ति देवसु जनानतकन्धरेण श्रीराघवेन्द्र भवता तव सुप्रभातम्। छात्रा इमे परिमलादिनिबन्धपाठ्या भागावलोकनकृतः पठनाय सज्जाः उत्तिष्ठ पाठय सुधा मधुरारवेण श्रीराघवेन्द्र भवता तव सुप्रभातम्। शास्त्रेषु पूर्णदिशना अपि पण्डितास्ते द्वारासते स्वबहु संशययापनाय उत्तिष्ठ छिन्दि हृदयस्थित संशयांस्तान् श्रीराघवेन्द्र भवता तव सुप्रभातम्। मन्त्रालये सुरुचिरे वरतुङ्गभद्रा तीरङ्गते सकलदैवतसन्निधाने बृन्दावने निवसते गुरवेऽर्पितोऽहम्
श्रीराघवेन्द्र भवता तव सुप्रभातम्। सन्तान सम्पदति शुद्ध विरक्ति भक्ति विज्ञानमुक्तिमुख सर्वफलप्रदातः वाग्देह सौष्ठवकराति पवित्रमूर्ते श्रीराघवेन्द्र भवता तव सुप्रभातम्। चिन्तामणिः सुरतरुः सुरधेनुपूर्वा भक्तेष्टदानकुशले त्वयि नम्र नम्राः स्वीये पदे समभिषिच्य समर्चयन्ति श्रीराघवेन्द्र भवता तव सुप्रभातम्। नानर्ति भक्तिभरपूरितदासगोष्ठिन् विस्मृत्य देहमुतलोकमिमं स्मरन्ति त्वां स्मारयन्त्यतुलनारदगानगोष्ठिम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। खञ्जोऽपि धावति जडः कवितां विधत्ते मूकोऽपि वक्ति बहु पश्यति सर्वमन्धः येडः शृणोति कृपया तव पश्य लीलाम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। वृन्दावनेषु जगतीतलमध्यगेषु सर्वेषु सन्निहितया बहुरम्यमूर्त्या सर्वेष्टमाकलय सन्त्यज भूमिशय्या श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीकृष्ण भक्तिमतुलामवलम्ब्यमाने सर्वास्ति शक्तिरितिडिण्डिमघोषपूर्वम् यो भूबुधस्वमहिमातिशयप्रकाशैः श्रीराघवेन्द्र भवता तव सुप्रभातम्। त्वां त्वत्समं स्वसदृशं भवतः प्रभावम् दृष्ट्वा जहाति जनता खलु नास्तिकत्वम्। आस्तिक्यवर्धन जगद्गुरुवर्य भूमान् श्रीराघवेन्द्र भवता तव सुप्रभातम्। ऐरावत प्रमुख दैवत वाहनानि सिद्धानि सर्वविबुधैर्यभियापितानि तेषु स्थितो महिगतो दिश भक्तकामान् श्रीराघवेन्द्र भवता तव सुप्रभातम्। एतेति भक्तिभरिताः सुजयेन्द्र तीर्था बृन्दावनोद्भव समाकृशते महेऽस्मिन् अञ्चन्ति हेम कवचेन गुरो समेहि श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीराघवेन्द्र भवता तव सुप्रभातम्। तत्सुप्रभातपठनस्य सुखं प्रभातम् भूयात् त्वदीय कृपया मम सुप्रभातम्। त्वत्सुप्रभातकवनस्य च सुप्रभातम्। श्रीराघवेन्द्र भवता तव सुप्रभातम्। तत्सुप्रभातपठनस्य सुखं प्रभातम् भूयात् त्वदीय कृपया मम सुप्रभातम्। त्वत्सुप्रभातकवनस्य च सुप्रभातम्। यो नो धृतः पापकोपा लक्ष्मीनारायणाभिधः अञ्जाम्यहमुपाध्यायः सुप्रभातेन तं गुरुम्। श्रीमदप्पणाचार्यकृत श्रीराघवेन्द्रस्तोत्रम् श्रीपूर्णबोधगुरुतीर्थपयोधिपारा कामारिमाक्ष शिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवाळिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्ति जगत्सु सत्त्वा नीचोच्च भावमुखनक्रगणैः समेता
दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्र वाग्देवता सरिदमुं विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वयभक्तिमध्यः अघातिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु मां सदायम्। श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयम् इष्टप्रदो मे सततं स भूयात्। भव्यस्वरूपो भवदुःखतूला सङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषानिरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्ति विज्ञानवाग्देहसुपाठवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः। यत्पादोदकसञ्चयः सुरनदीमुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुष्टापत्रयनाशनो भुवि महावन्द्यासुपुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिदो ग्रहमहापापावहस्तं श्रये। यत्पादकञ्जरजसा परिभूषिताङ्गाः यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचः तद्दर्शनं दुरितकाननदावभूतम्। सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्थ सुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्मे स्याद्भयापहः ज्ञानभक्तिसुपुत्रायुः यशस्वी पुण्यवर्धनः प्रतिवादिजयस्वान्त भेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो श्रीराघवेन्द्रान्न विद्यते अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो श्रीराघवेन्द्रान्न विद्यते दयादाक्षिण्यवैराग्य वाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो श्रीराघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति संशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौन्ध्य मुखा ये चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान् नित्यम् इष्टार्थ्यास्युर्न संशयः हन्तु नः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रये नित्यम् प्रार्थनां यः करोति सः इहामुत्राप्तसर्वेष्टो मोदते नात्र संशयः अगम्यमहिमा लोके राघवेन्द्रो महायशाः श्रीमध्वमतदुग्धाब्धि चन्द्रोऽवतु सदा नखः सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम्
करोमि तव सिद्धस्य बृन्दावनगतं जलम् शिरसा धारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारं करोम्यहम् तव सङ्कीर्तनं वेदशास्त्रार्थज्ञानसिद्धये संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्य जलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषे समुद्धर गुरो मामग्नरूपं सदा राघवेन्द्र गुरुस्तोत्रम् यः पठेत् भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिः स्यात् एढमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद्भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनमासाद्य पङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृतिः स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत् स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके दीपसंयोजनात् ज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यान्नात्र कार्या विचारणा राजचोरमहाव्याघ्र सर्पनक्रादिपीडनम् न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्मरन् यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत् तस्या सुखम् किञ्चन किन्त्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदयात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयस्योऽत्र हि इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्ह्यः पणाभिदैः।